अद्यबोधयोषो रायेति विद्मति यथा चिन्नो अबोधयः सत्यश्रवसि वाये सुजाते अश्वसूनृते यासु नीथेशौ चद्रथेभ्योच्छो दुहितर्दिवः साव्यच्छसहीयसि सत्यश्रवसि वाये सुजाते अश्वसूनृते सा नो अद्या भरद्वसुर्व्यच्छादुहितर्दिवः यो व्यौच्छसहीयसि सत्यश्रवसि वाये सुजाते अश्वसूनृते अभिये त्वा विभावरिस्तोमैर्गृणन्ति वह्नयः मघैर्मघोनि सुश्रियो दामन्वन्तः सुरातयः सुजाते अश्वसूनृते यच्चिद्धिते गणा इमे छदयन्ति मघत्तये परिचिद्वष्टयो दधुर्ददतो राधो अह्रयम् सुजाते अश्वसूनृते ऐषुधा वीरवद्यश उषो मघोनि सूरिषु येनो राधांस्यह्रया मघवानो अरासत सुजाते अश्वसूनृते तेभ्योऽद्युम्नम् बृहद्यश उषो मघोन्यावः यो नो राधांस्यश्व्या गव्या भजन्त सूरयः सुजाते अश्वसूनृते उत नो गोमतीर्ष आवह दुहितर्दिवः साकम् सूर्यस्य रश्मिभिः शुक्रैः शोचद्भिरर्चिभिः सुजाते अश्वसूनृते व्युच्छादुहितर्दिवो मा चिरन्तनुथा अपाः नेत्वा अस्तेन यथा रिपुन्तपाति सूरो अर्चिषा सुजाते अश्वसूनृते एतावद्वेदुषस्त्वम् भूयो वादातुमर्हसि या स्तोतृभ्यो विभावर्युच्छन्ति न प्रमीयसे सुजाते अश्वसूनृते युदद्यामानम् बृहती मृतेन ऋतापरीमरुणप्सुम् विभातीम् देवीमुषसं स्वरावहन्तीम् प्रतिविप्रासो मतिभिर्जरन्ते एषा जनन् दर्शता बोधयन्ती सुगान् पथः कृण्वती यात्यग्रे बृहद्रथा बृहती विश्वमिन्वोषा ज्योतिर्यच्छत्यग्रे अह्नाम् एषा गोभिररुणेभिर्युजानास्त्रे धन्तीरयिमप्रायुचक्रे पथोरदन्ती सुविताय देवी पुरुष्टुता विश्ववारा विभाति एषाव्येनी भवति द्विबर्हा आविष्कृण्वाना तन्वम् पुरस्तात् ऋतस्य पन्थामन्वेति साधु प्रजानति वनदिशो मिनाति एषा शुभ्रान तन्वो विधानोर्ध्वेव स्नाति दृशयेनो अस्तात् अपद्वेषो बाधमाना तमां स्युषा दिवो दुहिता ज्योतिषागात् एषा प्रतीची दुहिता दिवोर्न्योषे एव भद्रा निरिणीते अप्साः व्योर्न्वती दाशुषे वार्याणि पुनः ज्योतिर्युवतिः पूर्वथागः। ओ